प्रणतोऽस्म्यहम् श्रीगुरुम् प्रणतोऽस्म्यहम् सदाहम् सम्प्रदायज्ञम् सदाहम् सम्प्रदायज्ञम् संयमीन्द्रम् सदाश्रयम् संयमीन्द्रम् सदाश्रयम् सद्गुरुम् सच्चिदानन्दम् सद्गुरुम् सच्चिदानन्दम् सदाचारम् समाश्रये श्री श्री सच्चिदानन्देन्द्र श्री श्री सच्चिदानन्देन्द्र सरस्वती सद्गुरु सरस्वती सद्गुरु पादुकाभ्याम् नमः नमो नमः सद्गुरु पादुकाभ्याम् नमो नमः सद्गुरु पादुकाभ्याम् ॐ शान्ति शान्ति शान्तिः अस्मिन् दिने परमपूज्यानां श्री श्री सच्चिदानन्देन्द्र सरस्वती महास्वामिनाम् एकं संस्कृत उद्ग्रन्थम् अधिकृत्य गीर्वाणभाषायामेव उपन्यासं कर्तुं प्रयते इच्छामि। परमपूज्याः श्री श्री सच्चिदानन्देन्द्र सरस्वती सद्गुरवः वयोवृद्धाः तपोवृद्धाः ज्ञानवृद्धाः तथा आश्रमवृद्धाः महात्मानः ते सच्चिदानन्देन्द्र सरस्वतीसंयमिनः कन्नडशङ्कराः अभिनवशङ्कराः इति नाम्ना जनप्रियतया सर्वत्रापि प्रसिद्धास्सन्तः विराजन्ते। परमपूज्याः श्री श्री सच्चिदानन्देन्द्र सरस्वतीस्वामिनः कन्नडभाषायां देवभाषायाम् आङ्ग्लभाषायाञ्च शतत्रयाधिकानि पुस्तकानि रचितवन्तः। विशेषतः सर्वे ग्रन्थाः शाङ्करादैतवेदान्तसाधनसिद्धान्तरहस्यं द्योतयन्ति मुमुक्षूणाम्। ये मुमुक्षवः जिज्ञासवः साधकाः विशेषतः सन्यासिपुङ्गवः तेषां सद्गुरुवर्याणां ग्रन्थाः अमृतायमानास्सन्ति। ये कन्नडभाषां न जानन्ति तेषामर्थम् आङ्ग्लभाषायां, ये च आङ्ग्लभाषामपि न जानन्ति केवलं संस्कृतभाषां जानन्ति विद्वांसः तेषामर्थं संस्कृतभाषायाञ्च अनेकानि पुस्तकानि अनेकान् ग्रन्थान् लिखितवन्तः परमपूज्याः। कन्नडभाषायां शतद्वयाधिकं ग्रन्थान् लिखितवन्तः, संस्कृतभाषायां चत्वारिंशत् ग्रन्थान् लिखितवन्तः तथा आङ्ग्लभाषायाञ्च पञ्चचत्वारिंशदधिकपुस्तकानि लिखितवन्तः, आहत्य शतत्रयं भवेयुः। तथा च अध्यात्मप्रकाशकार्यालयः इति नाम्ना एकाम् आध्यात्मिकसंस्थां स्थापितवन्तः परमपूज्याः गुरुवर्याः। तस्यां संस्थायां पुस्तकप्रकाशनम् अध्यात्मप्रकाशः इति नाम्ना एकां मासपत्रिकाञ्च गुरवः ततः आश्रमात् मुद्रापयन्ति स्म। तथा च अध्यात्मविद्यानिलयः इति नाम कृत्वा तत्र अनेका विद्यार्थिनः तत्र स्थापयित्वा पाठनक्रमञ्च निरूपितवन्तः परमपूज्याः श्री श्री सच्चिदानन्देन्द्र सरस्वती संयमिनः।
गुरुणां वैशिष्ट्यं तु एतत् गुरुणां विशेषः अयम् यत् दण्डाधिकारिणां मध्यमाधिकारिणां उत्तमाधिकारिणां तथा च अत्यन्त उत्तम विमर्शकाधिकारिणां च अनेकानि पुस्तकानि लिखितवन्तः ये मन्दाधिकाराः केवलं भजनप्रियाः स्तोत्रप्रियाः जपप्रियाः तेषामर्थाय तादृशान् ग्रन्थान् लिखितवन्तः ये मध्यमाधिकारिणः तत्त्वजिज्ञासवः सन्ति तेषामर्थाय अनेकानि वेदान्तप्रकरणग्रन्थानि तथा च स्तोत्रग्रन्थानि च भगवत्पादानां व्याख्यानं कृतवन्तः कन्नडभाषायाम् अनुवादं कृतवन्तः ये तु उत्तमाधिकारिणः जिज्ञासवः तेषामर्थाय शाङ्करप्रस्थानत्रयभाष्याणि स्वीकृत्य तेषां भाष्याणाम् अनुवादं कृतवन्तः तथा च ये इतोप्यधिकतर उत्तमाधिकारिणः संशोधनप्रियाः शाङ्करभाष्ये किमुक्तं पूर्वाचीनवृत्तिकारैः किमुक्तम् अरुवाचीनव्याख्यानकाराणाम् अभिप्रायः कः इति ये अत्यन्त उत्तमाधिकारिणः येषां मनसि परिशोधनबुद्धिर्वर्तते तेषामर्थाय अनेकानि उद्ग्रन्थानि उद्ग्रन्थपुस्तकानि च लिखितवन्तः श्रीचरणाः तेषां संशोधनात्मकग्रन्थानां मध्ये अनेकानि पुस्तकानि विद्यन्ते माण्डूक्य रहस्यविवृतिः मूलाविद्या निरासः तथा च केशापहारिणी तथैव च वेदान्तप्रक्रिया प्रत्यभिज्ञा इत्यादयः ग्रन्थाः श्रीचरणैः रचितास्सन्ति एते ग्रन्थाः विमर्शात्मकाः ग्रन्थाः एतैः ग्रन्थैः मन्दाधिकारिणां मध्यमाधिकारिणां च अतिप्रयोजनं नास्ति ते किं वदन्ति अस्माकं चर्चा मास्तु अस्माकं संशोधनं मास्तु यतो भगवत्पादैः उपदिष्टं तत् श्रुत्वा मननं कृत्वा वयं कृतार्थाः भवेम इति मन्यन्ते ये तु शाङ्करप्रस्थानत्रयभाष्याणां विशेषस्वरूपं जिज्ञासन्ते तथा च अनेन किमुक्तम् अनेन किमुक्तम् अनेन किमुक्तम् भाष्यकारेण किमुक्तमिति सर्वत्रापि संशोधनदृष्ट्या एव विचारं कर्तुमिच्छन्ति तेषामपि प्रयोजनाय अस्मद्गुरवः परमपूज्याः सच्चिदानन्देन्द्रसरस्वतीस्वामिनः तादृशानेव विद्वत्परिपूर्णान् विमर्शात्मकान् ग्रन्थान् लिखितवन्तः तेषु ग्रन्थेषु मध्ये अयं ग्रन्थः श्रेष्ठतरः श्रेष्ठतमः अत्यन्तं श्रेष्ठतया दृश्यते अस्य ग्रन्थस्य नामधेयं वेदान्तप्रक्रियाप्रत्यभिज्ञा अयं तु नूनमपि श्रीचरणानाम् उद्ग्रन्थ एव आङ्ग्लभाषायां वदन्ति मैग्नम ओपस आर मास्टरपीस इति सद्गुरुपुङ्गवानां तत्त्वनिष्ठां ज्ञाननिष्ठां भाष्यनिष्ठां तपोनिष्ठां च ज्ञातुम् अयं ग्रन्थः अत्यन्तं साहाय्यं करोति जिज्ञासूनां अयं ग्रन्थः सद्गुरूणां वार्धक्ये लिखितः यदा सद्गुरूणां चतुरशीति वयः आसीत्
Chaturashiti Vayasara Sri Chana, 84-year-old, Tasmin Vardhakye, Ayam, Vedanta Prakriya Pratyavijnakshaha, Granthaha, Likhitaha, Rechitaha, Parishodhitaha, Mudrapitascha, Tasmin Kale, Aham, Gurunam Sannidhane Eva, Asam, Mayapitashtam. Aspin Granthe, Kova Visheshaha, Yadyapi Aneke Grantha Sante, Ekekasyapi Granthasya, Ekaha Visheshaha Vartyate Eva. Apitu, Asya Granthasya Visheshakaha Iti Prashte, Sijanaha Eva Lihitabandha, Vedanta Prakriya Pratyavijna, Iti Granthasya Namadeyam. Adhastat Likhyatem, Vedanteshu, Adratayaha, Asadharana Prakriyayaha, Satatvasya, Nirdharana Paraha, Nibandha. Ayam Granthaha, Nibandhana Rupaha, Nibandhonama, Yasneji Vadanti. Nibandhonama, Anekan, Vishayan, Sikritya, Vimrishya, Padavakya Pramanehi, Shruti Pramanehacha, Ayameva Siddhantaha, Idameva Tattvam, Idameva Tatpriyamiti, Yatra, Nirnayanti, Tasya Granthasya Namadeyam, Nibandha Iti, Ayam Nibandha Rupo Grantha, Chidusho Nibandha, Vedante Sho, Upanishatsu, Adratayaha, Sikratayaha, Asadharana Prakriyayaha, Asadharana Prakriyaka, Nirgunam, Nirvishesham, Nirupadhikam, Nishprapancham, Nama Rupa Rahitam, Advayam Param Brahma, Samarpayitum, Bodhayitum, Upanishadvihi, Vedantaihi, Sikrata, Adrata, Ukta, Kava Yeka Prakriya, Kaya Prakriya, Vedanteshu, Jagatkarana Bhutam Param Brahma, Upadishtabasti, Iti, Darshayitum, Satatvasya, Nirdharanartham, Ayam Granthaha, Likhitaha Iti, Sijanaha Pranami Eva Vadanti. Ataha, Asya Granthasya Mahatmyam, Adya Granthasya Mahima Samyajnayati Asmahi, Vedanta Prakriya Pratyavijna. Guruna Visheshaha Ayam, Grantham Likhitva, Grantha Vishayam Drushtva, Asya Granthasya Kimma Namadheyam Karniyam. Iti matva, tasya sarvasya api granthopadeshasya, saraha yata pathakana manase bhasate tatha namakanam kurvantisna. Prakriti aspin grante, vedanta prakriya pratyavijna iti namadheya. Kimma suchyate anena namna, vedanta prakriya, vedanteshu, isha kena katha prasna, Mundaka Mandutya, Aitareya Taitriya, Chandogya, Brahadaranyaka, Shvetashvetara, Kaushitaki, Jabaladishu, Vedanteshu, Prakriya, Prakriya Namakurthaha, Prakriyate, Anena, Iti Prakriya, Yena Kramena, Param Brahma, Upadishyate, Saha, Upadesha Kramaha, Prakriya Shabdena Katsyate, Vedanta Prakriya, Vedanteshu, Yadyapi, Anekaha Prakriya Santi, Prakriya Shabdaha Stilinga, Anekaha Prakriya Santi, Aneke Upadesha Prakaraha Santi, Teshu, Aneka Upakrameshu, Aneka Krameshu, Aneka Upadesha Krameshu Madhye, Anekasu
प्रक्रियासु मध्ये का वा प्रक्रिया, का वा प्रक्रिया अत्यंत सारभूता अत्यंत तात्पर्यवती प्रक्रिया, एतामेव प्रक्रिया मनुसत्या इतराः सर्वाः प्रक्रियाः प्रवर्तन्ते। काम प्रक्रियां विहाय इतरासां सर्वासां प्रक्रियाणां अवकाशैव नास्ति इति मत्वा गुरवः वदन्ति वेदान्त प्रक्रिया प्रत्यविज्ञा। प्रत्यविज्ञा इत्युक्ते तत्रैव वर्तते उपनिषत्सु एव ब्रह्मसूत्रभाष्ये एव सा प्रक्रिया वर्तते, अपि तु इयमेव प्रक्रिया वेदांत प्रक्रिया, इयमेव प्रक्रिया शंकर भाष्यकारेण उपात्ता प्रक्रिया इति सामान्यैः जनैः विद्वद्भिश्च न ज्ञायते। तथा प्रत्यभिज्ञा, प्रत्यभिज्ञा नाम विद्यमानायाः एव प्रक्रियायाः दर्शनम्। इयं प्रक्रिया अत्र वर्तते, इयं प्रक्रिया अत्र वर्तते, सर्वत्रापि उपनिषत्सु विराजमाना एका एव एषा प्रक्रिया इति दर्शयितुं निर्णेतुं निश्चेतुं प्रवृत्तोऽयं ग्रन्थः इति ग्रन्थस्य नाम्ना एव ज्ञायते। श्रीचरणाः अस्मिन् ग्रन्थे त्रीन् क्रमान् अनुसृतवन्तः, क्रमत्रयम्। प्रप्रथमतः शाङ्करभाष्यप्रक्रिया, शाङ्करभाष्यप्रस्थानम्, शङ्करभगवत्पूज्यपादाचार्यैः स्वीयप्रस्थानत्रयभाष्येषु स्वीकृतं प्रस्थानं किम्। समीचीनोऽयं ग्रन्थः शंकर भगवत पूज्य पादाचार्याणां भाष्यानि नाम कानि, कानि भाष्यानि स्वीकर्तव्यानि, कानि भाष्यानि यद्यपि शंकर भाष्यत्वेन प्रसिद्धानि सन्ति किमर्थं तानि त्याज्यानि इति निर्णयं कुर्वन्ति। सामान्यतः प्रस्थानत्रय भाष्यानि शंकराचार्यैः रचितानि, भगवद्गीता भाष्यम्, उपनिषद् भाष्यम्, ब्रह्मसूत्र भाष्यं च इति त्रीणि भाष्यानि शंकर भाष्याणि इति निर्णयं कृत्वा तत्रापि शंकर सिद्धांतं निर्णेतुं, शंकर हृदयं ज्ञातुं प्रधानं भाष्यं नाम ब्रह्मसूत्र भाष्यमेव। यद्यपि गीता भाष्यं शंकराचार्य कृतं, यद्यपि उपनिषद् भाष्यं च शंकराचार्य कृतं वर्ततान्नाम, तथापि एतेषु त्रिषु भाष्येषु मध्ये ब्रह्मसूत्र शंकर भाष्यस्यैव प्राधान्यं महत्वं इति गुरवः निर्णयं कुर्वन्ति। कुत इति चेत् अत्र विशेषतः शंकर भगवत पूज्य पादाचार्याः पदवाक्य प्रमाणानि स्वीकृत्य श्रुति युक्ति अनुभवांश्च स्वीकृत्य तत्त्व निर्णयं कुर्वन्ति। एकं सूत्रं स्वीकृत्य अस्य अधिकरणस्य विषयवाक्यं किम्, संशयः कः, पूर्वपक्षः कः, उत्तरपक्षः कः, सिद्धान्तः कः इति निर्णयं कुर्वन्ति। अतः ये शंकराचार्याणां हृदयं जिज्ञासन्ते ज्ञातुमिच्छन्ति, ये मुमुक्षवः अद्वैतवेदान्तसाधनसिद्धान्तमेव ज्ञातुमिच्छन्ति तैः अवश्यमेव प्रस्थानत्रय शाङ्करभाष्याणि अध्येतव्यानि। तत्रापि विशेषतः ब्रह्मसूत्र शंकर भाष्यमेव गुरुमुखात् अध्येतव्यम् इति निर्णयं कृत्वा श्रीचरणाः प्रवर्तन्ते शंकर प्रस्थान परीक्षा।
अद्भुतोऽयं ग्रन्थः अद्भुतश्च विषयः शांकर प्रस्थान परीक्षा शांकर प्रस्थाने एतत् शंकर प्रस्थानं शांकर प्रस्थानम् उभयथा भवति शंकरस्य प्रस्थानं शंकर प्रस्थानं शंकरस्य इदं शांकरं शंकरेण कृतं शांकरं शंकरेण प्रतिष्ठापितं शांकरं शंकरेण उक्तं शांकरं शांकरञ्च ततो प्रस्थानञ्च शांकरं प्रस्थानम् अस्मिन् ग्रन्थे गुरवः शांकर प्रस्थान परीक्षा प्राचीन वृत्तिकार प्रस्थान परीक्षा अरुवाचीन व्याख्यानकार प्रस्थान परीक्षा इति परीक्षां त्रिविधं कृत्वा श्रीचरणाः लिखितवन्तः इमं ग्रन्थम् अद्भुतोऽयं ग्रन्थः अनेन ग्रन्थेन अधीतेन मुमुक्षूणां मनसि निश्चयज्ञानं भवति अयमेव शाङ्करसिद्धान्तः अद्वैतसिद्धान्तस्य स्वरूपं नाम इदमेव इति ज्ञायते इदानीम् एवं प्राचीनवृत्तिकारपरीक्षायां शाङ्करप्रस्थानपरीक्षायाम् अरुमाचीन व्याख्यानकारपरीक्षायाञ्च प्रक्रिया नाम का वेदान्तप्रक्रिया प्रत्यभिज्ञा एतेषु सर्वेषु ग्रन्थेषु अवलोकितेषु कावा प्रक्रिया ज्ञायते इति दर्शयन्ति विशेषतः श्रीचरणाः सद्गुरवः वेदान्तप्रक्रियास्वरूपं दर्शयितुं केवलं प्रस्थानत्रय शाङ्करभाष्यग्रन्थान्येव स्वीकृतवन्तः यद्यपि प्राचीनग्रन्थेषु अन्याः प्रक्रियाः दर्श्यन्ते अरुवाचीन ग्रन्थेषु च अनेकाः प्रक्रियाः दर्श्यन्ते ताः प्रक्रियाः श्रीचरणैः न स्वीकृताः शाङ्करप्रस्थानत्रयभाष्येषु भगवद्गीताभाष्ये उपनिषद्भाष्येषु वेदान्तमीमांसाभाष्ये च कामा प्रक्रिया अनुस्यूता स्वीकृता आदृता इत्येव विशेषतः दर्शयन्ति तथा च प्रक्रियास्वरूप निर्णयव्याजेन अविद्यास्वरूपं मायास्वरूपं परब्रह्मस्वरूपं जगत्कारणस्वरूपं जीवन्मुक्तिस्वरूपं विदेहमोक्षस्वरूपं सद्योमुक्तिस्वरूपं वेदान्तप्रामाण्यस्वरूपं ज्ञब्रह्मज्ञानमहत्त्वं मुक्तिस्वरूपम् इत्यादीनि अनेकान् विषयांश्च अस्मिन् ग्रन्थे लिखितवन्तः एकस्यां घण्टायाम् अस्य ग्रन्थस्य परिचयं कर्तुं न शक्यते तथापि यथामति करोमि प्रप्रथमतः श्रीचरणाः वदन्ति शाङ्करप्रस्थानत्रयभाष्येषु यद्यपि अनेकाः प्रक्रियाः स्वीकृताः यथा कार्यकारणप्रक्रिया किमर्थम् एषा प्रक्रिया परं ब्रह्म दर्शयितुं परस्य ब्रह्मणः स्वरूपं किम् स वा एष मानज आत्मा अजरो अमरो अमृतो अवयो ब्रह्म इति परस्य ब्रह्मणः स्वरूपं दर्शयितुम् ऐतदात्म्यमिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति तत्त्वं दर्शयितुं परस्य ब्रह्मणः पारमार्थिकं स्वरूपं दर्शयितुं ज्ञानादेव मोक्षः इति ज्ञानमोक्षयोः स्वरूपं दर्शयितुं यद्यपि शङ्करभगवत्पूज्यपादाचार्यैः स्वीयभाष्येषु अनेकाः प्रक्रियाः स्वीकृताः सन्ति यथा कार्यकारणप्रक्रिया उपनिषत्सु ब्रह्मणः जगत्कारणत्वं तथा जगतः ब्रह्मकार्यत्वञ्च अनेकेषु मन्त्रेषु उपदिश्यते यतो वा इमानि भूतानि जायन्ते
तस्माद्वाये तस्माद्आत्मनः आकाशसंभूतः एतस्माज्जायते प्राणः इत्यादिषु मन्त्रेषु परं ब्रह्म जगतः कारणमित्युच्यते. अनेन किं ज्ञायते? ओहो, उपनिषत्सु कार्यकारणप्रक्रिया स्वीकृता. ब्रह्मा कार्यं कारणं जगत्कार्यभूतं कार्यभूतस्य प्रपञ्चस्य स्वकारणात् ब्रह्मणः अनन्यत्वम् इति दर्शयितुम् उपनिषत्सु कार्यकारणप्रक्रिया स्वीकृता यद्यपि दृश्यते तथापि गुरवः वदन्ति अध्यारोपापवादप्रक्रिया एव प्रधाना प्रक्रिया. अध्यारोपापवाद उपदेशक्रमः एव मुख्यः क्रमः. तं क्रमं तां प्रक्रियाम् अनुसृत्यैव इतराः सर्वाः प्रक्रियाः प्रवर्तन्ते इति दर्शयन्ति. सा एका प्रक्रिया, तथा च पञ्चकोशप्रक्रिया. अत्र श्रीचरणाः लिखन्ति पञ्चकोशप्रक्रिया नाम का? अन्नमयकोशः प्रथमः, प्राणमयकोशः द्वितीयः, मनोमयकोशः तृतीयः, विज्ञानमयकोशः चतुर्थः, आनन्दमयः कोशः पञ्चमः इति उदाहृत्य पञ्चकोशान् उदाहृत्य अनन्तरं पञ्चकोशविलक्षणं, पञ्चकोशास्पदं, पञ्चकोश कारणभूतम् आत्मानं दर्शयति. अस्य उपदेशक्रमस्य नामधेयं किम्? पञ्चकोशोपदेशक्रमः, उपदेशक्रमः. प्रक्रिया इति अनर्थान्तरं. प्रक्रिया इत्युक्तेऽपि उपदेशक्रमः इत्युक्तेऽपि एक एव अर्थः. तथा च अवस्थात्रयप्रक्रिया माण्डूक्योपनिषदि, कठोपनिषदि, बृहदारण्यकोपनिषदि अवस्थात्रयप्रक्रिया. अवस्थाः कति वर्तन्ते? तिस्रः अवस्थाः, सत्यं वा? तथा च कति स्थानानि? त्रीणि स्थानानि. जागरितस्थानं, स्वप्नस्थानं, सुप्तिस्थानं. जागरितावस्था, स्वप्नावस्था, सुषुप्त्यवस्था इति तिस्रः अवस्थाः स्वीकृत्य अनन्तरं वैश्वानरः प्रथमः पादः, तेजसः द्वितीयः पादः, प्राज्ञस्तृतीयः पादः इति तस्य स्वरूपञ्च सम्यक् दर्शयित्वा अनन्तरं नान्तःप्रज्ञं न बहिष्प्रज्ञं नोभयतःप्रज्ञम् इत्यादि मन्त्रेण अवस्थात्रय रहितस्य अवस्थात्रय आस्पदस्य अवस्थात्रय कारणभूतस्य आत्मनः स्वरूपं दर्शयति. का अवस्थात्रय प्रक्रिया? एवमेव जीवेश्वरप्रक्रिया. जीवो नाम जिज्ञासुः, परं ब्रह्म नाम जिज्ञास्यम्. यस्मिन् ब्रह्मणि जिज्ञास्यत्व जिज्ञासुत्व जिज्ञासारूपः विभागः नास्ति तस्मिन्नेव ब्रह्मणि विभागं कल्पयित्वा परं ब्रह्म जिज्ञास्यम् अथातो ब्रह्म जिज्ञासा इत्यस्मिन् सूत्रे ब्रह्मणः जिज्ञास्यत्वं जिज्ञासोः जिज्ञासुत्वं शास्त्रस्य प्रामाण्यं च उपदिष्टम्. अतः अस्याः प्रक्रियायाः नामधेयं किं? जीवेश्वरप्रक्रिया इति. जीवः कर्माणि कृत्वा उपासनं कृत्वा फलमनुभूय तस्मात् विरक्तः सन् वेदान्तविचारं कृत्वा ब्रह्मज्ञानं प्राप्य ब्रह्मज्ञानफलात् अविद्यां निरस्य मुक्तो भवति इति एषा प्रक्रिया. अस्याः प्रक्रियायाः नामधेयं किं? जीवेश्वरप्रक्रिया इति. तथैव शास्त्रप्रामाण्यप्रक्रिया. परं ब्रह्म आत्मत्वेन अवगन्तुम् अस्माकं प्रमाणं किम्? शास्त्रयोनित्वात्.
शास्त्रादेव प्रमाणात् जगत्कारणभूतं ब्रह्म ज्ञायते इति वदन्ति। शास्त्रं प्रमाणं, मुमुक्षुः प्रमाता, परं ब्रह्म प्रमेयं। किं परमार्थतः ब्रह्म प्रमेयं, किं परमार्थतः जीवो नाम परस्मात् ब्रह्मणः भिन्नः जिज्ञासुः, किं शास्त्रं सर्वदा प्रमाणभूतम्। अप्रमाणभूते शास्त्रे प्रामाण्यं कल्पयित्वा तथा च परब्रह्मस्वरूपभूते मुमुक्षौ जिज्ञासुत्वं कल्पयित्वा तथा च अप्रमेयभूते परस्मिन् ब्रह्मणि प्रमेयत्वं च अध्यारोप्य शास्त्रं परं ब्रह्म ज्ञापयति। अतः सर्वत्रापि गुरुणाम् अभिप्रायेण अध्यारोपापवाद प्रक्रिया एव प्रधाना प्रक्रिया। अस्यां प्रक्रियायामेव इमां प्रक्रियाम् आश्रित्यैव इतराः सर्वाः प्रक्रियाः वर्तन्ते इति दर्शयन्ति। न केवलं श्रीचरणाः वाचा वदन्ति, किन्तु वाक्यानि दर्शयन्ति। तादृशानि वाक्यानि उपनिषत्सु वर्तन्ते, तादृशानि वाक्यानि शाङ्करभाष्येषु दृश्यन्ते इति पौनःपुन्येन दर्शयन्ति। अयं तु प्रथमो भागः। अतः श्रीचरणानाम् अभिप्रायेण सर्वासु उपनिषत्सु सर्वेषु वेदान्तेषु निर्गुणं परं ब्रह्म अवगमयितुं दर्शयितुं उपात्ता, स्वीकृता, आदृता प्रक्रिया का अध्यारोपापवाद प्रक्रिया एव इति वदन्ति। तथा च अस्याः प्रक्रियायाः नामधेयं वा, अस्याः प्रक्रियायाः महत्वं वा, प्रामाण्यं वा कुत्र कस्मिन् वाक्ये भगवता शङ्करेण दर्शितमिति श्रीचरणाः प्रश्नम् उद्भाव्य वदन्ति भगवद्गीता भाष्ये। तथा च सम्प्रदायविदां भजनम् अध्यारोपापवादाभ्यां निष्प्रपञ्चं प्रपञ्च्यते इति गीताभाष्यवाक्यं स्वीकृत्य प्रमाणत्वेन निक्षिप्य गुरवः तद्वाक्यानुसारेण सर्वाणि भाष्यवाक्यानि योजयितव्यानि इति दर्शयन्ति। तत्र भगवत्पादाः शङ्कराचार्याः वदन्ति, अयमेव नूतन्नूनं सम्प्रदायः। वेदान्तसम्प्रदायो नाम अध्यारोपापवादप्रक्रिया, वेदान्त उपदेशक्रमो नाम अध्यारोपापवादप्रक्रिया इति वदन्ति। कुत इति चेत् तथा च सम्प्रदायमिदो वदन्ति, तथा च सम्प्रदायविदां वचनं, सम्प्रदायविदां वेदान्तसम्प्रदायविदाम् इदं वचनमिति शङ्करभगवत्पूज्यपादाचार्याः वदन्ति। किं तद्वचनम्? अध्यारोपापवादाभ्यां निष्प्रपञ्चं प्रपञ्च्यते। अत्यन्तं समीचीनं वाक्यमिति निष्प्रपञ्चं ब्रह्म, निर्गताः प्रपञ्चाः यस्मात् तत् निष्प्रपञ्चं प्रपञ्चरहितं धर्मरहितं गुणरहितं नामरूपरहितं अवयवरहितं भेदरहितं ब्रह्मणः नामधेयं निष्प्रपञ्चं ब्रह्म इति। एतत् निष्प्रपञ्चं ब्रह्म कथम् उपदिशन्ति वेदान्ताः इति पृष्टे अध्यारोपापवादाभ्याम्। अध्यारोपः अपवादः अध्यारोपापवादौ, अध्यारोपश्च अपवादश्च अध्यारोपापवादौ इति द्वन्द्वसमासः रामश्च लक्ष्मणश्च रामलक्ष्मणादिति। अत्र प्रथमतः अध्यारोपं कृत्वा शास्त्रेण, अनन्तरं स्वेनैव
अध्यारोपितस्य अपवादः क्रियते। अतः अस्याः प्रक्रियायाः नामधेयं किम्? अध्यारोपापवाद प्रक्रिया इति। कुतः? तत्र श्लोकस्य पूर्वार्थमात्रं विद्यते, उत्तरार्थं तु अनेकैः पण्डितैः संयोजितः। अध्यारोपापवादाभ्यां निष्प्रपञ्चं प्रपञ्च्यते शिष्यानां बोधसिद्ध्यर्थं तत्त्वज्ञैः कल्पितः क्रमः इति वाक्यं प्रमाणत्वेन स्वीकृत्य सद्गुरुपुङ्गवाः इमं उद्ग्रन्थं लिखितवन्तः वेदान्तप्रक्रियाप्रत्यभिज्ञा इति। गुरवः वदन्ति इयमेव एका प्रक्रिया, इयमेव एका प्रधाना प्रक्रिया, इयमेव श्रेष्ठा अत्यन्त उत्तमा प्रक्रिया। अनया एव प्रक्रियया निष्प्रपञ्चं ब्रह्म, निर्गुणं ब्रह्म, निर्विशेषं ब्रह्म प्रत्यगात्मत्वेन शास्त्रेण उपदिश्यते तथा गुरुभिश्च प्रदर्श्यते इति दर्शयन्ति। अनन्तरं द्वितीयं कार्यं किं कृतवन्तः इत्युक्ते प्राचीनपस्थानपरीक्षा। शाङ्करादैतवेदान्तसिद्धान्तः अयं वदामि कोऽयं? ब्रह्मज्ञानं वस्तुतन्त्रम्। ब्रह्मज्ञानं नाम न तत् कर्तृतन्त्रं न च तोदनातन्त्रम्। परं ब्रह्म यथास्ति तथैव केवलं ज्ञातव्यम्। ब्रह्मज्ञानस्य स्वातन्त्र्यं, स्वतन्त्रेण ब्रह्मज्ञानेन मोक्षः जायते। ब्रह्मज्ञानेन सह विधिर्वा, नियोगो वा, होमो वा, पूजा वा, ध्यानं वा न किञ्चित् कर्तव्यम्। परिशुद्धं ज्ञानं, ब्रह्मज्ञानं, स्वतन्त्रं ज्ञानं, तस्य नामधेयं वस्तुतन्त्रं ब्रह्मज्ञानं, तदेव मोक्षं प्रति साधनं भवति। परमार्थतस्तु मोक्षः ब्रह्मज्ञानेन प्राप्यते इति न, ब्रह्मज्ञानमेव मोक्षः। ब्रह्मावगतिर्हि पुरुषार्थः। ब्रह्मावगतिः, ब्रह्मावगमः, ब्रह्मविज्ञानं, ब्रह्मात्मज्ञानं, ब्रह्मानुभवः इति पर्यायपदानि। यदा ब्रह्मानुभूतिः जाता, यस्मिन् क्षणे अहं ब्रह्मास्मि इति ब्रह्मज्ञानं जातं, स एव मोक्षः इति शाङ्कराद्वैतवेदान्तसिद्धान्तः। मोक्षं प्रति साधनानि नापेक्ष्यन्ते। ब्रह्मज्ञानेनैव अविद्यानिवृत्तिः, अविद्यानिवृत्त्या एव मोक्षः। अतः ब्रह्मज्ञानानन्तरं यत्किञ्चित् कृत्वा मोक्षः प्राप्यते इति वादः अनुभवविरुद्धः, श्रुतिविरुद्धः, शाङ्करसिद्धान्तविरुद्धश्च भवति इति दर्शयित्वा तर्हि साधनानि नापेक्ष्यन्ते वा इति प्रश्नमुद्भाव्य साधनान्यपेक्ष्यन्ते। ब्रह्मज्ञानं प्रति साधनान्यपेक्ष्यन्ते। ब्रह्मज्ञानं प्राप्तुम् अवश्यमेव मुमुक्षुभिः साधनान्यनुष्ठातव्यानि। नित्यानित्यवस्तुविवेकः, इदामिहामुत्तरार्थफलभोगविरागः, शमदमादिसाधनसम्पत् मुमुक्षुत्वञ्च कर्मयोगः तथा च विशेषतः ज्ञानभक्तियोगः उपासनायोगः इत्यादीनि अनेकानि साधनानि। तानि सर्वाण्यपि साधनानि न मोक्षप्राप्त्यर्थानि, किन्तु ब्रह्मज्ञानप्राप्त्यर्थमिति दर्शयित्वा ज्ञानादेव मोक्षः। मोक्षो नाम सद्यो मोक्ष एव, मुक्तिर्नाम सद्यो मुक्तिरेव। का नाम मुक्तिः? मुक्तिर्नाम किं? ब्रह्मण्यवस्थानमुक्तिः, स्वाप्न्यवस्थानमुक्तिः इति दर्शयित्वा निर्णयं कृत्वा अनन्तं श्रीचरणाः
प्रवर्तन्ते किमिति प्राचीन वृत्तिकारैः किमुच्यते अस्मिन् विषये तथा च अर्वाचीन व्याख्यानकारैः किमुच्यते इति विमर्शं कुर्वन्ति महान् ग्रन्थः प्राचीन वृत्तिकारः इत्युक्ते भर्तृप्रपञ्चान् स्वीकृत्य वृत्तिकारान् स्वीकृत्य प्राचीन वृत्तिकाराः अनेके आसन् शंकर भगवत पूज्यपादाचार्येभ्यः पूर्वं ये भगवद्गीतासु तथा उपनिषत्सु तथा ब्रह्मसूत्रभाष्यानि सूत्राणि च स्वीकृत्य व्याख्यानं कृतवन्तः तेषां सर्वेषां नामधेयं प्राचीन वृत्तिकाराः इति तेषु मध्ये अनेकान् अत्र गुरवः लिखितवन्तः एते प्राचीन वृत्तिकाराः इति प्रायशः दश वा एकादश वा गण्यन्ते अहं केवलम् उदाहरणं यच्छामि इदानीं प्राचीन वृत्तिकारेषु के के आसन् प्रपञ्च प्रविलयवादिनः वासनाक्षयवादिनः अनन्तरं कर्म ज्ञान समुच्चयानुष्ठानवादिनः नियोगवादिनः उपासनावादिनः अविद्यादेशवादिनः इति अनेके आसन् तान् सर्वान् स्वीकृत्य श्रीचरणाः विमर्शनं कृत्वा भगवता शङ्करेण ते सर्वे वृत्तिकाराः खण्डिताः सन्ति कुतः तैः उच्यमानाः विषयाः अनुभवविरुद्धाः श्रुति असम्मताः इति दर्शयन्ति तद् विमर्शं कृत्वा अत एव भगवान् शङ्करः स्वीयं भाष्यं रचितवान् विशेषतः भर्तृप्रपञ्चानां मतं खण्डितवन्तः भगवन्तः शङ्कराचार्याः तमेव क्रममनुसृत्य श्रीचरणाः अपि सम्यक्तया विमर्शनं कृतवन्तः अनन्तरम् अरुवाचीनवेदान्तप्रस्थानपरीक्षा राम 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 अरुवाचीनवेदान्तिनः इत्युक्ते कोऽर्थः प्राचीनवेदान्तिनः शाङ्करप्रस्थानम् अनन्तरम् अरुवाचीनवेदान्तिनः अरुवाचीनवेदान्तिनः इत्युक्ते कोऽर्थः शङ्करभगवत्पूज्यपादाचार्याणाम् अनन्तरं ये ये भाष्यकाराः व्याख्यानकाराः व्याख्याकाराः वर्तन्ते तेषां सर्वेषामपि एकं नामधेयम् अरुवाचीनव्याख्यानकाराः तेषु मध्ये अनेके विद्यन्ते अत्र श्रीचरणाः केवलं अष्टौ वा नव वा दश वा तादृशान् अरुवाचीनवेदान्तिनः स्वीकृतवन्तः इदानीं तेषाम् अभिप्रायञ्च श्रीचरणविमर्शनं कृतवन्तः प्रप्रथमतः ब्रह्मसूत्रशाङ्करभाष्यं तस्य भाष्यस्य व्याख्यानं कृतवन्तः महात्मानः पद्मपादाचार्याः इति पद्मपादाचार्याः प्रप्रथमव्याख्यानकाराः शाङ्करब्रह्मसूत्रभाष्यस्य तस्याः व्याख्यायाः नामधेयं पञ्चपादिका इति तत्पूर्वं तु शाङ्करभाष्य समकाले विद्यमानाः अनेके आसन् तेषां मध्ये मण्डनमिश्राः इति मण्डनमिश्राः शङ्कराचार्यसमकालीनाः ते ब्रह्मसिद्धिमिति ग्रन्थं लिखितवन्तः ब्रह्मसिद्धिग्रन्थं स्वीकृत्य पञ्चपादिकाकाराणां पद्मपादाचार्याणां व्याख्यानं स्वीकृत्य अत्र के के दोषाः विद्यन्ते के दोषाः भाष्यकाराणां सम्मताः के दोषाः भाष्यकाराणां विरुद्धाः इति दर्शयन्ति अनन्तरं पद्मपादाचार्याणां
पञ्चपादिकाव्याख्यानस्य उपरि अन्यः महात्मा विवरणं कृतवान्। विवरणमिति पञ्चपादिकाग्रन्थव्याख्यान उपव्याख्यानं। तस्य विवरणव्याख्यानस्य कर्ता प्रकाशापयति इति एकः सन्यः। सर्वेऽपि यतयः एव शाङ्करसम्प्रदाये अनेके महात्मानः, अनेके तपस्विनः, अनेके यतयः, अनेके महात्मानः आसन्। ते सर्वेऽपि शाङ्करभाष्यं दृष्ट्वा तेन भाष्येन आकर्षितास्सन्तः व्याख्यानं कृतवन्तः। प्रकाशात्मयतयः काम पद्मपादाचार्यैः लिखितायाः पञ्चपादिकाव्याख्यायाः उपरि व्याख्यानं कृतवन्तः। तस्य उपव्याख्यानस्य नामधेयं विवरणमिति, अत एव विवरणप्रस्थानमिति प्रसिद्धिर्जाता। अनन्तरम् अन्यः महात्मा विमुक्तात्मयतिः इति, सः इष्टसिद्धिः इति नाम्ना व्याख्यानं कृतवान्। अनन्तरं सुरेश्वराचार्यवार्तिकप्रस्थानपरीक्षा। अत्र विशेषतः अस्मद्गुरवः पूज्यपादाः सच्चिदानन्देन्द्रसरस्वतीस्वामिनः सुरेश्वरप्रस्थानपरीक्षा इति नाम्ना अनेकान् विषयान् दर्शितवन्तः। सुरेश्वराचार्याः शङ्कराचार्याणां साक्षात् शिष्याः। सुरेश्वराचार्यैः नैष्कर्म्यसिद्धिः रचिता, तैत्तरीयभाष्यवार्तिकं रचितं, बृहदारण्यकभाष्यवार्तिकं रचितमिति सुरेश्वराचार्याणाम् अनेकानि पुस्तकानि स्वीकृत्य विमर्शनं कृत्वा सुरेश्वराचार्यैः अपि एषा प्रक्रिया स्वीकृता अस्ति। यद्यपि शङ्करसुरेश्वराचार्ययोः मध्ये कश्चन विशेषः विरोधाभासः इव दृश्यते, तथापि नासौ विरोधः विद्येति दर्शितवन्तः। अनन्तरं वाचस्पतिमिश्रैः रचितः अपरो ग्रन्थः अद्वैतसिद्धिः इति, श्रीजनः वदन्ति सिद्धिचतुष्टयपरीक्षा। सिद्धिचतुष्टयं सुरेश्वराचार्याणां नैष्कर्म्यसिद्धिः, विमुक्तात्मयतीनाम् इष्टसिद्धिः, वाचस्पतिमिश्राणाम् अद्वैतसिद्धिः, तथा च मण्डनमिश्राणां ब्रह्मसिद्धिः। राम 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 राम। सिद्धिचतुष्टयग्रन्थाः एतान् ग्रन्थान् स्वीकृत्य सम्यक् अध्ययनं कृत्वा एतेषु सिद्धिचतुष्टयग्रन्थेषु कथं भाष्यकाराणां सम्मतत्वं विरोधः वर्तते दर्शितवन्तः। को वा लिखति, को वा एवं विचारं करोति? अतः अयं ग्रन्थः मेरुतुल्यो ग्रन्थः अवश्यम् अध्येतव्यम्। अनेन ग्रन्थेन अधीतेन अस्माकं ज्ञायते सच्चिदानन्देन्द्र सरस्वती सद्गुरूणां वैदुष्यं, विमर्शात्मा स्वभावः, तथा च अध्ययनं ब्रह्मनिष्ठता सर्वं ज्ञायते। अनन्तरं श्रीहर्षः इति महान् पण्डितः, तेन एकं ग्रन्थं एकः ग्रन्थः लिखितः अस्ति खण्डनखण्डखाद्यमिति, तस्यापि विमर्शनं कृतम्। आनन्दबोधानां न्यायमकरन्दः, चित्सुखाचार्याणां तत्त्वप्रदीपिका इत्यादीनि व्याख्यानानि स्वीकृत्य एतेषु सर्वेष्वपि ग्रन्थेषु शाङ्करभाष्यसम्मताः अंशाः के, शाङ्करभाष्यविरुद्धाः अंशाः के इति दर्शितवन्तः श्रीचरणः। विशेषतः अस्य ग्रन्थस्य तात्पर्यं द्वयम्। एकम् अध्यारोपापवादप्रक्रिया एव प्रधानभूता प्रक्रिया, तामेव प्रक्रियामाश्रित्य सर्वाः इतराः प्रक्रियाः वर्तन्ते। अध्यारोपापवादनाम्नि एषा प्रक्रिया
न अनेकेषु एकतमा प्रक्रिया नाम यथा कार्यकारणप्रक्रिया पञ्चकोशप्रक्रिया जीवेशप्रक्रिया शास्त्रप्रामाण्यप्रक्रिया अवस्थात्वप्रक्रिया तथा च अध्यारोपापवादप्रक्रिया इति न स्वीकार्यं किन्तु अध्यारोपापवादप्रक्रिया एव प्रक्रिया सा एव एका प्रक्रिया सा एव मुख्या प्रक्रिया सा एव प्रधाना प्रक्रिया तया एव प्रक्रियया स्वीकृतया परं ब्रह्म ज्ञायते तां प्रक्रियां विहाय त्यक्त्वा इतरासां प्रक्रियाणां अवकाशः एव नास्ति इति एतं विषयं श्रीजनाः अस्मिन् ग्रन्थे विस्तृत्य दर्शितवन्तः कुत इति चेत् निरुपाधिकस्य ब्रह्मणः निरूपस्य ब्रह्मणः अद्वयस्य ब्रह्मणः कथं वा प्रतिपादकत्वं केन वा प्रतिपादकत्वं यथा न निरोधो न चोत्पत्तिः न बद्धो न च साधकः न मुमुक्षुः न विमुक्तः इत्युक्ते कथं ज्ञायते अस्माकम् अतः एकः गुरुः एते शिष्याः शास्त्रं वेदान्ताः इति परिकल्प्य वेदान्तेषु प्रमाणत्वम् अध्यारोप्य परस्मिन् ब्रह्मणि ज्ञेयत्वमध्यारोप्य जीवेषु ज्ञातृत्वञ्च अध्यारोप्य शास्त्रम् उपदिशति अनन्तरं शास्त्रमेव वदति अहं न प्रमाणभूतम् हे जिज्ञासवः योऽयं न प्रमातृभूतः तथा परं ब्रह्म न च प्रमेयम् ब्रह्मणि अध्यारोपदृष्ट्या कल्पितं प्रमेयत्वं शास्त्रे स्वेन कल्पितं प्रमाणत्वं तथा जीवेषु अध्यारोपितं प्रमातृत्वञ्च शास्त्रं स्वयमेव अपवदति तत्त्वमसि अहं ब्रह्मास्मि अयमात्मा ब्रह्म इत्यादि वाक्येषु जीवब्रह्मणोः ऐक्यं प्रदर्श्यते खलु अस्याः प्रक्रियायाः नामधेयम् अध्यारोपापवादप्रक्रिया इति दर्शयन्ति द्वितीयं तात्पर्यं तु ब्रह्मज्ञानस्य महिमा ब्रह्मज्ञानस्य महत्त्वं किन्नाम ब्रह्मज्ञानं यथाभूतं ज्ञानं ब्रह्मणः यथावत्स्वरूपावज्ञानमेव ब्रह्मज्ञानं न एतद् ब्रह्मज्ञानं कर्तृतन्त्रम् ब्रह्मज्ञानं सम्पाद्य तावता कृतगत्यो न भवति ब्रह्मज्ञानानन्तरं मोक्षं प्राप्तिं प्रति यत्किञ्चित् कर्तव्यम् इत्येव सर्वे वदन्ति स्म प्राचीनवृत्तिकाराः सर्वेऽपि केवलेन ब्रह्मज्ञानेन प्राप्तेन मोक्षः न भवति मोक्षं प्राप्तुं यत्किञ्चित् कर्तव्यमिति वदन्ति स्म तं सिद्धान्तम् अनूद्य भगवत्पादाः शङ्कराचार्याः अपि स्वीयभाष्येषु खण्डितवन्तः इति दर्शयन्ति अतः ब्रह्मज्ञानेनैव मोक्षः ब्रह्मज्ञानसमकालमेव अविद्यानिवृत्तिः अविद्यानिवृत्तिसमकालमेव संसारदुःखनिवृत्तिर्भवति इति दर्शयित्वा उपनिषत्सु उपदिष्टः विषयः एष एव इति शङ्करभगवत्पूज्यपादाचार्यैः स्वीयभाष्येषु ग्रन्थेषु प्रदर्शितम् इति विस्तरेण विमृश्य अनूद्य खण्डनं कृत्वा परमपूज्याः श्री श्री सच्चिदानन्देन्द्र सरस्वतीस्वामिनः अस्मिन् ग्रन्थे दर्शितवन्तः सन्ति संस्कृतविदुषाम् अयं ग्रन्थः अमृतायमानः ये पण्डितास्सन्ति ये जिज्ञासवस्सन्ति ये एतादृशाः महात्मानः यतयः तेषाम् एषः ग्रन्थः
ವೇದಾಂತ ಪ್ರಕ್ರಿಯಾ ಪ್ರತ್ಯವಿಜ್ಞಾ ರೂಪ ಸಾರತಮಃ ಅಮೃತಾಯಮಾನೋ ಗ್ರಂಥ ಕಾಮಧೇನು ಸದೃಶ ಕಲ್ಪವೃಕ್ಷ ಸದೃಶ ಅಸ್ತಿ ಏತಾದೃಶಂ ಗ್ರಂಥಂ ಲಿಖಿತವತಾಂ ಪರಮ ಪೂಜ್ಯಾನಾಂ ಸಚ್ಚಿದಾನಂದೇಂದ್ರ. ಸರಸ್ವತಿ ಸದ್ಗುರು ಸಾಷ್ಟಾಂಗ ಪ್ರಣಾಮ ಕ್ಷಮಾಪೇಕ್ಷಂತೆ ಯತಯ ನ ಕಿಂಚಿದಪೇಕ್ಷಂತೆ ಫಲಂ ಖಾದಿತುಂ ನಾಸನ್ ಏಕಂ ಕದಲಿ ಫಲಂ ನಾಸೀತ್ ನ ಕಿಂಚಿದಪೇಕ್ಷಂತೆ ಲಿಖಿತ್ವಾ ಸರ್ವದಾ ಪಾಠನ ಉಪದೇಶ ಲೇಖನ ಕೃತ್ವಾ ಕೃತಾರ್ಥ ಸಂಜಾತಃ ಯೇಷಃ ಗ್ರಂಥ ಏವ ಸಚ್ಚಿದಾನಂದೇಂದ್ರ ಸರಸ್ವತಿ ಸದ್ಗುರು ಸ್ವರೂಪ. ಅತಃ ಏತಂ ಗ್ರಂಥಂ ಸರ್ವೇ ಜನಾ ಸಮ್ಯಕ್ ಪಠಂತು ಅಧ್ಯಯನ ಕುರುವಂತು ಸರ್ವೇಪಿ ಜೀವನ್ಮುಕ್ತಾಃ ಭವಂತು ಇತ್ಯುಕ್ತ್ವಾ ಅಸ್ಯ ಪ್ರವಚನಸ್ಯ ಅವಕಾಶಂ ಕೃತವತಾಂ ಮಹಾತ್ಮನಾಂ ಸದ್ಗುರು ಭಕ್ತಾನಾಂ ಮಿತ್ರವರ್ಯಾಣಾಂ ಸಂಜೀವ ಮೂರ್ತಿನಾಂ ವಿಶೇಷತಃ ಕೃತಜ್ಞತಾಂ ಪರಿಸಮಾಪ್ಯ ಅಯಂ ಉಪನ್ಯಾಸಾರ್ಥಮಯ ಪರಿಸಮಾಪ್ಯತೆ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ವಂದೇತಂ ಸಚ್ಚಿದಾನಂದಂ ಯತಿವರ್ಯಂ ಮಹಾಮಹಿಂ ವೇದ ವೇದಾಂತ ಸಾರಜ್ಞಂ ಸದ್ಗುರುಂ ಪ್ರಣತೋಸ್ಮ್ಯಹಂ ಶ್ರೀಗುರುಂ ಪ್ರಣತೋಸ್ಮ್ಯಹಂ ಸದಾಂ ಸಂಪ್ರದಾಯಜ್ಞಂ ಸಂಯಮೀಂದ್ರಂ ಸದಾಶ್ರಯಂ ಸದ್ಗುರುಂ ಸಚ್ಚಿದಾನಂದಂ ಸದಾಚಾರಂ ಸಮಾಶ್ರಯೇ. ನಮೋ ನಮಃ ಸದ್ಗುರು ಪಾದುಕಾಭ್ಯಾಂ. ನಿಜ ಮುಕ್ತಿಗೆ ಸಾಧನ ಬೇಕಿಲ್ಲ. ವೇದಾಂತ ದರ್ಶನದ ಭದ್ರ ಬುನಾದಿ ಶ್ರುತಿ ಯುಕ್ತಿ ಸಾರ್ವತ್ರಿಕ ಪರಿಪೂರ್ಣಾನುಭವ. ತಾನು ಅಂದರೆ ಆತ್ಮನು ನಿತ್ಯಶುದ್ಧ ನಿತ್ಯಬುದ್ಧ ನಿತ್ಯಮುಕ್ತ ಸ್ವರೂಪ. ಶಂಕರರು ಹೇಳಿದ ಹಾಗೆ ಆತ್ಮಾಹಿ ನಾಮಸ್ವರೂಪಂ. ಶುದ್ಧನಾದ ಆತ್ಮನಿಗೆ ಸಂಸ್ಕಾರವೆಂಬುದು ಸಲ್ಲದು. ಕಾರಣ ಆಕಾಶದಂತೆ ನಿರವಯವ ನಿರ್ವಿಶೇಷ ಸ್ವರೂಪ. ಶ್ವೇತಾಶ್ವತ ರೂಪನಿಷತ್ತೂ ಸಹ ಆತ್ಮನನ್ನು ನಿಷ್ಕಲಂ ನಿಷ್ಕ್ರಿಯಂ ಶಾಂತಂ ನಿರವದ್ಯಂ ನಿರಂಜನಂ ಎಂದು ಭಗವಾನ್ ಸುರೇಶ್ವರರು ನೈಷ್ಕರ್ಮ್ಯ ಸಿದ್ಧಿಯಲ್ಲಿ ಉತ್ಪಾದ್ಯಮಾಪ್ಯಂ ಸಂಸ್ಕಾರ್ಯಂ ವಿಕಾರ್ಯಂಚ ಕ್ರಿಯಾಫಲಂ ನೈವಂ ಮುಕ್ತಿರ್ಯತಸ್ತಸ್ಮಾತ್ ಕರ್ಮ ತಸ್ಯ ನ ಸಾಧನಂ ಎಂದು ಎಚ್ಚರಿಸಿದ್ದಾರೆ. ಅಂದರೆ ಉಂಟು ಮಾಡತಕ್ಕದ್ದು, ಹೋಗಿ ಪಡೆಯತಕ್ಕದ್ದು, ಮಾರ್ಪಡಿಸತಕ್ಕದ್ದು, ಸರಿಪಡಿಸತಕ್ಕದ್ದು ಇವು ಕರ್ಮದ ಫಲವು. ಆದರೆ ಮುಕ್ತಿ ಎಂದರೆ ಕೇವಲ ಅಜ್ಞಾನದಿಂದ ಬಿಡುಗಡೆ ಮಾತ್ರವಾದ್ದರಿಂದ ಈ ನಾಲ್ಕರಲ್ಲಿ ಯಾವುದೂ ಅಲ್ಲ. ಹಾಗಾಗಿ ಕೇವಲ ಕರ್ಮವು ಎಂದಿಗೂ ಆತ್ಮಜ್ಞಾನಕ್ಕೆ ಸಾಧನವಲ್ಲ. ಜೀವನ ಸ್ವರೂಪ ಆತ್ಮವೆಂದೇ ತಿಳಿದ ಮೇಲೆ ಬ್ರಹ್ಮವಾಗುವುದಿಲ್ಲ, ಸತ್ತ ಮೇಲೂ ಬ್ರಹ್ಮವಾಗುವುದಿಲ್ಲ. ಇಲ್ಲಿ ಈಗ ಮುಕುತರು ನಾವೆಲ್ಲ, ಬಂಧವೇ ಇಲ್ಲ. ನಾವು ತಿಳಿದಿರಲಿ ತಿಳಿಯದಿರಲಿ ಎಂದೆಂದೂ ಬ್ರಹ್ಮಸ್ವರೂಪರೇ, ಪರಿಪೂರ್ಣರೇ. ಶ್ರುತಿ ಮಾತೆಯ ಹಿತವಚನ ಎಂದಿಗೂ ಸುಳ್ಳಲ್ಲ. ಮತ್ತೊಂದು ಕಡೆ ಸುರೇಶ್ವರಾಚಾರ್ಯರು ಅಜ್ಞಾನ ಹಾನಿ ಮಾತ್ರತ್ವಾತ್ ಮುಕ್ತೇಹೇ ಕರ್ಮ ನ ಸಾಧನಂ ಎಂದಿದ್ದಾರೆ. ಆತ್ಮನಲ್ಲಿ ಗುಣದೋಷಗಳು ಇಲ್ಲ. ಆದ್ದರಿಂದ ಎದ್ದೇಳಿ, ಇಂದಿನಿಂದಲೇ ಈಗಲೇ ಸದ್ಗುರುವು ದೊರಕಿರುವಾಗಲೇ ಸತ್ಯದರ್ಶನವನ್ನು ಶಾಂಕರ ಪ್ರಸ್ಥಾನತ್ರಯ ಭಾಷ್ಯದ ಮೂಲಕ ಅನುಭವದಲ್ಲಿ ಕಾಣುವ ಅನುಗ್ರಹ ಶ್ರೀ ಶ್ರೀಗಳಿಂದ ಆಗಲಿ. ಈಗ ಕೇಳೋಣ ಮುಕ್ತಿಯ ನೈಜ ಚಿತ್ರಣ. ಮುಕ್ತಿಗೆ ಸಾಧನ ಬೇಕಿಲ್ಲ, ಜ್ಞಾನ ಸಾಕಲ್ಲ. ಸಾಧನ ಬೇಕಿಲ್ಲ, ಜ್ಞಾನ ಸಾಕಲ್ಲ. ಮುಕ್ತಿಗೆ ಸಾಧನ ಬೇಕಿಲ್ಲ,
ಜ್ಞಾನ ಸಾಕಲ್ಲ ಯುಕ್ತಿಯೊಳಿದ ತಿಳಿಯಲು ಯುಕ್ತಿಯೊಳಿದ ತಿಳಿಯಲು ಬಲ್ಲಾತಗೆ ಬಂಧವೂ ನಿಜಕ್ಕೂ ಇಲ್ಲವಲ್ಲ ಮುಕ್ತಿಗೆ ನಿಜ ಮುಕ್ತಿಗೆ ಸಾಧನ ಬೇಕಿಲ್ಲ ಜ್ಞಾನ ಸಾಕಲ್ಲ ಬರಲಾರದಲ್ಲ ಇಲ್ಲ ದೀಹ ಮುಕುತಿ ಬರಲಾರದಲ್ಲ ಬರೆನಿಲ್ಲದಲ್ಲ ಬರೆನಿಲ್ಲದಲ್ಲ ನಾವೆಲ್ಲರೂ ಮುಕುತರು ಬಂಧ ಮಿಥ್ಯವಲ್ಲದಿಲ್ಲ ಮುಕ್ತಿಗೆ ನಾವೆಲ್ಲರೂ ಮುಕುತರೂ ಬಂಧ ಮಿಥ್ಯವಲ್ಲದಿಲ್ಲ ಮುಕ್ತಿಗೆ ನಿಜ ಮುಕ್ತಿಗೆ ಸಾಧನ ಬೇಕಿಲ್ಲ ಜ್ಞಾನ ಸಾಕಲ್ಲ ದೋಷಗಳು ಇಲ್ಲ ಯಮಾತ್ಮಂಗೆ ಗುಣ ದೋಷಗಳು ಇಲ್ಲ ನಿಷ್ಕಲನಲ್ಲ ನಿಷ್ಕಲನಲ್ಲ ಪರಮಾತ್ಮಂಗೆ ಸಂಸ್ಕಾರವು ಸಲ್ಲವಲ್ಲೇವಲ್ಲ ಮುಕ್ತಿಗೆ ಪರಮಾತ್ಮಂಗೆ ಸಂಸ್ಕಾರವು ಸಲ್ಲವಲ್ಲೇವಲ್ಲ ಮುಕ್ತಿಗೆ ನಿಜ ಮುಕ್ತಿಗೆ ಸಾಧನ ಬೇಕಿಲ್ಲ ಜ್ಞಾನ ಸಾಕಲ್ಲ ಎಲ್ಲ ಮುಕ್ತಿಗೆ ಯಮಾತ್ಮನೆ ಬ್ರಹ್ಮವೆಂದಿಹುದೆಲ್ಲ ಶ್ರುತಿ ಸಟೆ ಎಲ್ಲ ಮುಕ್ತಿಗೆ ನಿಜ ಮುಕ್ತಿಗೆ ಸಾಧನ ಬೇಕಿಲ್ಲ ಜ್ಞಾನ ಸಾಕಲ್ಲ ಶಂಕರ ಗುರು ಬಲವೇದ ಸಾರವೆಲ್ಲ ಮುಕ್ತಿಗೆ ವಲ್ಲಭ ಶಂಕರ ಗುರು ಬಲವೇದ ಸಾರವೆಲ್ಲ ಮುಕ್ತಿಗೆ ನಿಜ ಮುಕ್ತಿಗೆ ಸಾಧನ ಬೇಕಿಲ್ಲ ಜ್ಞಾನ ಸಾಕಲ್ಲ
ಯುಕ್ತಿಯೊಳಿದ ತಿಳಿಯಲು ಯುಕ್ತಿಯೊಳಿದ ತಿಳಿಯಲು ಬಲ್ಲಾತಗೆ ಬಂಧವು ನಿಜಕ್ಕೂ ಇಲ್ಲವಲ್ಲ ಮುಕ್ತಿಗೆ ನಿಜ ಮುಕ್ತಿಗೆ ಸಾಧನ ಬೇಕಿಲ್ಲ ಜ್ಞಾನ ಸಾಕಲ್ಲ ಜ್ಞಾನ ಸಾಕಲ್ಲ ಜ್ಞಾನ ಸಾಕಲ್ಲ